रुद्राय ओम नमस्ते रुद्रविन्यतो देशवे नमः नमस्ते स्तुतन्वदेवाभ्यामुदे नमः या देशशिवतमां शिवं बभूवदेतनो शिवाशरभ्यायातपदयानुद्रमणया या ते रुद्रशिवातनो रघोराभावगाशनीन्दयानस्तनभाषन्दमय गिरिशन्ताभिषाकसैः यामिषङ्गिरिशन्तस्ते एं विभसस्तवे शिवाङ्गिरद्रताङ्गणमाहि पुंसे पुरुषं जगतो शिवेन वच सात्वागिरिशाच्छापदामधि यदा न सर्वमिथ्यगतेक्ष्पपुं सुमना असुदज्झगोस्तदिवत्तामृतमोदैभ्यो हविषगुम् अहीकुञ्ज सर्वां जम्भयं स्रवा आच्चतुदान्यः असव्यस्ताम्रऋतपुरुषमङ्गलः ये चेमागं रुद्रविदो दीक्षितदासाशो वैशाखमी धीमहि असभ्यो वसर्वद्रीग्रीवो विलोहितः उदयनं गोपादृशनदृशनदार्घ्यः उदयनं विश्वाभूतानि सत्पुष्टो मृडयाग्रः नमोऽस्तु नीलग्रीवाय सहस्राक्षाभीडशे अदो यस्य सत्त्वानोऽहं देभ्यो करं नमः ब्रह्मञ्जतन्वनस्वामुभयोरात्तियोज्जां यात्सुतस्तिशुभहं पराता भगवोवा अवतत्स्वनमस्तकं सहस्राक्षस्य देशुदे निशीर्यजन्यानामुकाशमूनस्मनो भवान् विज्ञन्दनकवर्धनाविशल्यभारभागं मदहानेशन्निश्चेषुवा वृश्चेशङ्गदेः या देहि तिर्मोडश्चमहस्ते बभूवधेतनुः तयास्मान् विश्वतस्त्वमक्ष्मै परिभुजन् नमस्ते अश्वाय ध्यानादताय दुष्टवे उपाभ्यमुतदे नमो बाहुभ्यां परिधन्वने परिदेतन्वनोहेतिरस्मान्मुत्कृष्वतः अदो एषरिस्तभारे अस्मिन्निदेतम् हर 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 नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यवर्णाम्बरिणीं सुवर्णरहितां दधान् चन्द्राभिहृन्मयीं लक्ष्मीं जातवेदों मावहन्तां मावह जातवेदो लक्ष्मीमुपघामिनीं यस्यां हिरण्यमिन्देहङ्गाश्वं मृषानहम् अश्वपूर्वां रथमध्यामस्ति नादा प्रबोधिनीं श्रियं देवीमुपत्ते श्रीमादेवी च सदां कांशोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं वृत्तान्द्रपहन्तीं पद्मे श्रितां पद्मवर्णां दामियोपत्ते श्रियं चन्द्रां प्रभाषां यशाज्वलन्तीं श्रीं लोक्यते वसुष्ठावधारां तां पद्मिनीं शरणमहं प्रपद्ये आलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो दिशातो वनस्पतिस्तौक्षोधबिल्वः तस्य वराणि तपसा नदन्तु भाग्यान्तराज्याच्च भाग्या लक्ष्मीः उपैतुमां देवस